श्रीगुरुभ्यो नमः। हरिः ओं। नेत्राभ्याम् ओं केशवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविन्दाय नमः। ఫోన్ చేశారా? ఏం చెప్పలేదు. केशवाय नमः, नारायणाय नमः, माधवाय नमः, गोविन्दाय नमः, विष्णवे नमः, मत्स्योदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, शङ्करशनाय नमः, वासुदेवाय नमः, दर्शनाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, भगवत्ताय नमः, नारसिंहाय नमः, अष्टाय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमः। श्रीं उत्तिष्ठन्तोपनिषदाचाः यते बालकाः येते श्यामविरोधेन ब्रह्मकल्पतमारभे त्वं भोः भोः कुन्द्रः महामुञ्जनः तवः गोविन्दत्यं मो दत्सवितर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् त्वमापो ज्योतिरसमृतं ब्रह्मभोर्भुवस्वरम्। श्री भगवदाग्नेय भगवद्गीते चतुर्दशे सवने द्वितीय मुहूर्ते श्री महाविष्णुराग्नेय वर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्वेतवराहकल्पे वैवस्वतन्वन्तरे कलियुगे प्रथमपादे शम्भोद्वीपे भरतवर्षे रथगण्डे मेघदक्षिणदिग्भागे श्रीशैलसवदिग्भागे महानद्योर्मध्यदेशे अस्मिन् वर्तमानं व्यावहारिकचान्द्रमानेन श्रीप्लवनामसंवत्सरे शुभपक्षे शुभदुदो शुभवासरे शुभनक्षत्र शुभयोग शुभकरण एवं गुण विशेषणप्रतिष्ठायामस्यां द्विजमास्याः गोत्रस्यां गौतमगोत्रस्य गोपालाचरणं सत्यवतिनान्यस्य यामिनीनं धामिनीनं सह कुटुम्बानां गौतमगोत्रस्य रामाचरण लक्ष्मणं नरसिंहानं सह कुटुम्बानां गौतमगोत्रस्य कृष्णमस्य सूर्यमणं ऐश्वर्यं महिमदनं सह कुटुम्बानां ऐश्वर्यानन्दस्य हेमन्तनं सह कुटुम्बानां ब्रह्मऋषिगोत्रस्य नमर्दीनं च कल्याणानन्दस्य अक्षतलक्ष्मीनिधिकानं सह कुटुम्बधानगोत्रस्य अशोकचारिणानन्दस्य लक्ष्मीबाईनं सुप्रविष्कुमार नवज्योतिनां च कार्तिकीनां भारतीयानं स्वातीनां सह कुटुम्बानां उपनेतगोत्रस्य अशोकं रूपान् कौशिकं धुरणानि तुरल्यदनं सह कुटुम्बानां सुवर्णगोत्रस्य चन्द्रमूर्तिनं वैशालिनं सह कुटुम्बानां भारतगोत्रस्य वेङ्कटरमणारेड्डं श्रीदेवनं सायमनस्वनं सायमनोदरनं सह कुटुम्बं त्रिशैलगोत्रस्य नारायणानन्दस्य अन्नपूर्णदिशान्तेनं कृष्णदेवनं सह कुटुम्बानां बालकुलगोत्रस्य कृष्णरेड्डी होमनस्य सायितं रेड्डं सह कुटुम्बानां बालकुल इरिकिनोलगोत्रस्य शरच्चन्द्रचित्रेण विल्कणशोभानन्दस्य भगवान् रेड्डं सह कुटुम्बानां कुर्दनालगोत्रस्य हर्षवर्धन रेड्डस्य मणीशनं नरसिंहं निमतनं सह कुटुम्बानां साङ्ख्यानगोत्रस्य श्रीचरणनन्दस्य विजयलक्ष्मणं श्रीकण्ठं मनुषनं च वर्णिकानं श्रीनाथनं द्रवन्तिनं सहस्रं सह कुटुम्बानां कश्यपगोत्रस्य मुखे शेषिङ्गनं सोनिनन्दस्य विकासनं अभिषेकनं सह कुटुम्बानां चिरकुनोलगोत्रस्य महिपालरेड्डस्य मञ्जनानन्दस्य यशवन्तरेड्डं कवितानं सह कुटुम्बानां चौरसेनगोत्रस्य मनोचरिणस्य सुधाकरस्य कृष्णानन्दस्य बाल्य वेङ्कटनं सह कुटुम्बानां दामेलगोत्रस्य वेङ्कटरमणानन्दस्य लक्ष्मीनं सह कुटुम्बानां अपोनश्यगोत्रस्य वंशीकृष्णं च हिमदानं सह कुटुम्बानां वैद्युतिमहाराजगोत्रस्य विजयकुमाररामस्य विष्णुवर्णिकानां कल्याणं च विष्णुवर्णिकानां च युवनचौर्यानां सह कुटुम्बानां विपरीतगोत्रस्य विकासनन्दस्य पावननन्दस्य लक्ष्मीश्रीनन्दस्य वैभवानन्दं सह कुटुम्बानां नक्षत्रगोत्रस्य भानुशङ्कर नैनन्दस्य अनिकानन्दस्य रव्यानन्दस्य सहितनन्दस्य कुटुम्बानां विपुलपालगोत्रस्य मल्लेशनन्दस्य नागमनन्दस्य परमेश्वरनं साहित्यानन्दस्य माधवनं सह कुटुम्बानां विपुलगोत्रस्य नागवेङ्कटसन्दीपनन्दस्य मोनिकानन्दस्य ज्ञानजितेन्द्रानन्दस्य वेङ्कटरामनन्दस्य श्यामनन्दं सह कुटुम्बानां शिरकटगोत्रस्य नरेशनन्दस्य नागराणीनन्दस्य मलेश्वरं सात्विकनन्दस्य मन्वितांस्य मनन्मनं सह कुटुम्बानां बैलिपालगोत्रस्य बाबूरामनन्दस्य शिवकुमारेण कृष्णकिरणांश विनयकार्तिकं दीप्तिमारेण कियानांश रोहितनं सह कुटुम्बानां पश्चिमगोत्रस्य सत्यनारायण चन्द्रकरणं नवीनकुमारं सुनीतानं सहर्षं लक्ष्मीनां सह कुटुम्बानां यालकुलगोत्रस्य मोहनरेड्डस्य वाजनं ऋषिकेशरेड्डं सह कुटुम्बानां चित्तमालगोत्रस्य वेणुगोपालरेड्डस्य उमादेवीनन्दस्य हर्षवर्धनरेड्डस्य हरिवर्धनरेड्डं सह कुटुम्बानां पद्मनीलगोत्रस्य शिवप्रसादनन्दस्य स्वातिनन्दस्य सौरदीदनं सुब्बारामस्य वेङ्कटरमणं सह कुटुम्बानां भारतराजगोत्रस्य हरिरामनन्दस्य शेषनन्दस्य वेङ्कटश्रीकण्ठं सह कुटुम्बानां कौण्डिन्यगोत्रस्य नरेन्द्रगौडनन्दस्य अनितानन्दस्य शशिधरगणेशकृतिकानन्दस्य आदित्यकानन्दस्य विनयकुमारगौडं समन्तिकानं सह कुटुम्बानां कौण्डिन्यगोत्रस्य श्रीधरगौडनन्दस्य राधिकानन्दस्य सौम्यानन्दस्य विजयसाईगौडं राजनं सह कुटुम्बानां
कौंडिन्यगोत्रस्य नागभूषणगौण्डस्य स्वरूपिणस्य साहित्यगण संगीतनं सहकुटुम्बानां जगदाभरणगोत्रस्य वेङ्कटरमणमूर्तिनन्दस्य अरुणानन्दस्य फल्गुनिनं सहकुटुम्बानां रामानन्दगोत्रस्य सन्दीपनन्दस्य शरणनन्दस्य श्रीकान्तैनं सहकुटुम्बानां भास्वरब्रह्मणेश्वरस्य नागराजनन्दस्य श्रीलतानन्दस्य शिवकुमारनन्दस्य आज्ञानं सहकुटुम्बानां गरुडगोत्रस्य चन्द्रवर्णस्य वक्रादेवनन्दस्य पृथ्वीनन्दस्य कृष्णनन्दस्य देवीनं सहकुटुम्बानां नागस्य शान्तस्वरूपपात्रनन्दस्य प्रवालिनन्दस्य यानन्दस्य ऋषियानं सहकुटुम्बानां मिथुनकुलगोत्रस्य मिथुनकुलगोत्रस्य ईश्वररावनन्दस्य सत्यवतीनन्दस्य लोकेशनन्दस्य ललितानन्दस्य गुरुशरणनन्दस्य मिहिरानन्दस्य किशोरनन्दस्य श्रीलतानन्दस्य निखिलानन्दस्य निखितानन्दस्य गान्धिनं निधुनन्दस्य सहकुटुम्बानां आदिराजगोत्रस्य सूर्यनारायणमूर्तिनन्दस्य करुणासिनं सहकुटुम्बानां कौण्डिन्यगोत्रस्य कनकराजनन्दस्य सीतानन्दस्य ऋत्विकनन्दस्य सायरक्षितानां सहकुटुम्बानां मुक्तिनगोत्रस्य शिवशङ्करेड्नन्दस्य ज्योष्ठानन्दस्य साईष्ठानन्दस्य अरुणानं सहकुटुम्बानां जिलकरगोत्रस्य भवनकुमारनन्दस्य पद्मावती ग्रन्थानं सागमनं सहकुटुम्बानां जिलकरगोत्रस्य पवनकुमारनन्दस्य पद्मावती ग्रन्थानं सागमनं सहकुटुम्बानां वसिष्ठमहाशिवगोत्रस्य ग्रन्थकुमारनन्दस्य प्रियङ्कानन्दस्य अक्षितान् जयरामनन्दस्य सहकुटुम्बानां दक्षिणमहागोत्रस्य शङ्करनन्दस्य लक्ष्मीदेवं मनोहरनन्दस्य भानुदेवं मिहिरानं गौतमनं सहकुटुम्बानां मार्कण्डेयगोत्रस्य अशोधनं सुवर्णं संवेदनं जलितानं सहकुटुम्बानां वार्धवरसगोत्रस्य साम्बशिवदीपट्टनन्दस्य शैलजानन्दस्य रवीन्द्र श्रुतेन प्रभादेवीनं सहकुटुम्बानां वसिष्ठमहाशिवगोत्रस्य साई दिनेशनन्दस्य श्रावणनन्द्रिहानं सहकुटुम्बानां मार्कण्डेयगोत्रस्य रामोहनं नीलकण्ठं साङ्गत्यं प्रीतिनं सहकुटुम्बानां चन्द्रकुलगोत्रस्य विष्णुवर्धनस्य अजितानन्दस्य विक्रमानं सहकुटुम्बानां गौतमगोत्रस्य पट्टाभिरामाशरणनन्दस्य माधवीनं सहकुटुम्बानां बालकगोत्रस्य रविचन्द्रनन्दस्य रामनीलानं सहकुटुम्बानां मातृगोत्रस्य इयं वंशनन्दस्य लक्ष्मीदिव्यानन्दस्य लक्ष्मीवृक्षनं सहकुटुम्बानां निरुपगोत्रस्य रवीन्द्रनन्दस्य सुबहिनहकरणस्य कार्तिकरणस्य रामसुब्बारेड्डस्य नागलक्ष्मीनन्दस्य सहकुटुम्बानां कश्यपऋषिगोत्रस्य अनुजनस्य विषयनं सहकुटुम्बानां कश्यपऋषिगोत्रस्य प्रवीणकुमारनन्दस्य अमानन्दस्य ऋत्विकनन्दस्य मानसीनं सहकुटुम्बानां नृत्यं बेडगोत्रस्य सरोजिनीबाईनन्दस्य भाग्यानन्दस्य श्रीनिवासनं कवितानं सिद्धार्थनं सहस्रनं सहकुटुम्बानां सम्राट्गोत्रस्य इंदिराबाईनन्दस्य मोहन शिवकुमारनं श्रुतिनं अभिषेकनं सहकुटुम्बानां पुरीगोत्रस्य राजेन्द्रनन्दस्य निर्वाणनन्दस्य गणेशनं सहकुटुम्बानां पुरजालगोत्रस्य अभिषेकनन्दस्य रेणुकानन्दस्य अधीत्रिनन्दस्य रियान्सनं सहकुटुम्बानां भारद्वाजगोत्रस्य दत्तोषानन्दस्य उमानन्दस्य विनायकनं सहकुटुम्बानां मार्कण्डेयगोत्रस्य श्रीकान्तनन्दस्य महेश्वरनं सखितं अरुषं सहकुटुम्बानां सोलोलगोत्रस्य विश्वनाथप्रसादयादवनन्दस्य सदनानन्दस्य श्रेयांशयादवनन्दस्य नितीक्षयादवनं सहकुटुम्बानां पशुपतिगोत्रस्य अशोककुमारं शरदनन्दस्य हरीशनन्दस्य विक्टोरियानं दियानं सिद्धानं सहकुटुम्बानां पाण्डवगोत्रस्य बालकृष्णानन्दस्य मञ्जुलानन्दस्य नीलदयानन्दस्य तेजस्विनं नीलस्विनं देवांशं सहकुटुम्बानां बलकृष्णस्य सत्यवतीदेवनन्दस्य फणिकुमारं श्रीगौरीनन्दस्य निष्कानन्दस्य अर्जुननन्दस्य पारशरदनन्दस्य रमेशनन्दस्य नीलनन्दस्य सहकुटुम्बानां दोगर्लगोत्रस्य दयानन्द यादवनन्दस्य वरलक्ष्मीनन्दस्य वाणेशनन्दनन्दस्य नागराजयादवनं सहकुटुम्बानां कुलमालगोत्रस्य रोशननन्दस्य हिन्दूनन्दस्य अक्षितनन्दस्य सहकुटुम्बानां खण्डगोत्रस्य साईकिरणनन्दस्य प्रतिभानं शम्भुकनन्दनं सहकुटुम्बानां भूधरगोत्रस्य नरसिंहानन्दस्य विजयलक्ष्मीनन्दस्य चन्द्रशेखरनन्दस्य लतानन्दस्य सहकुटुम्बानां भूषणगोत्रस्य गीताश्रीनन्दस्य राजचन्द्रहासनं पुनर्रविनं सहकुटुम्बानां भारद्वाजगोत्रस्य रतनं बालराजनं सञ्जयनं ऐश्वर्यं अच्युतानन्दं कार्तिकेयराजनं सहकुटुम्बानां जमदग्निगोत्रस्य शङ्कर रावणनन्दस्य शोभा राणीनन्दस्य शिवकुमारनन्दस्य राधिकानन्दस्य गायत्रीनन्दस्य महेशनन्दस्य रियानन्दं सहकुटुम्बानां कौण्डिन्यगोत्रस्य जयराम गौडनन्दस्य राणीनन्दस्य अरुणकुमारनन्दस्य निकितानन्दस्य हर्षवर्धनं सहकुटुम्बानां चन्द्रपालगोत्रस्य हरिप्रसादरेड्डं ज्योतिर्जितेन्द्र प्रसादरेड्डं विनीत प्रसादरेड्डं सहकुटुम्बानां परशुरामगोत्रस्य जयकुमारनन्दस्य लतादेवीनन्दस्य रुद्रानन्दार्यनं सहकुटुम्बानां कौण्डिन्यगोत्रस्य वासुगोनन्दस्य काव्यानन्दस्य प्रणवीनन्दस्य
यशस्विनं सह कुटुम्बानां आरुट्लगोत्रस्य हनुमन्तः लक्ष्मणं च बाधनन्दस्य स्वातिनन्दस्य रुक्मिणं साहित्यनं सह कुटुम्बानां सनातनगोत्रस्य रघुचारिनन्दस्य लावण्यनन्दस्य दीपकनन्दस्य पवननन्दस्य चन्दूचारिणं सह कुटुम्बानां सनातनगोत्रस्य लोकश्रीनन्दस्य अरुणनन्दस्य विननदेवमनं सह कुटुम्बानां पुरुगोत्रस्य कोटेश्वर रावणनन्दस्य देशकुमारनन्दस्य वेङ्कटसेन मर्षितानं सह कुटुम्बानां गार्गे गोत्रस्य संजयनं रविनं च भास्करनं सह कुटुम्बानां बालकैगोत्रस्य सोमयानन्दस्य रूपादेवीनन्दस्य शरण्यनन्दस्य ऋतिशनिनिशनं सह कुटुम्बानां मधुरपालगोत्रस्य सुधाकरेणं धरोधनन्दस्य श्रीकृष्णं हरिदेवं सरादेवं मयूखनं सह कुटुम्बानां टङ्गुटुर्गोत्रस्य वरुणकुमारिनन्दस्य दुष्मन्तन्मिहं च वदन्मोहनं बुलक्ष्मीदेवनं सह कुटुम्बानां कौण्डिन्यगोत्रस्य धनचक्रं गौडनन्दस्य राजेश्वरीनन्दस्य हर्षवर्धनगौडनं सह कुटुम्बधनाथनगोत्रस्य सिद्धार्थानन्दस्य वेदर्शन शोभानन्दं सह कुटुम्बानां मोदनगोत्रस्य रामभूपालनन्दस्य श्रावणनन्दस्य गोवर्धननन्दस्य विजयलक्ष्मीनं सह कुटुम्बानां मार्कण्डेयगोत्रस्य वेणुगोपालनन्दस्य वाणीश्रीनन्दस्य विनीतं प्रत्युषनं सह कुटुम्बानां कोमलगोत्रस्य अच्युतरेड्नन्दस्य पद्मानन्दस्य राजेश्वरीनं नम्रतानं सह कुटुम्बानां विधवालगोत्रस्य रविशङ्करनन्दस्य रजनीनन्दस्य उमामहेश्वरनं विजयलक्ष्मीनं सह कुटुम्बानां वसिष्ठगोत्रस्य विश्वनाथरवीन्द्रनन्दस्य निर्मलदलितं सह कुटुम्बानां भारतपतिगोत्रस्य मधुनारायणनन्दस्य निखिलानं सह कुटुम्बानां काश्यपतिगोत्रस्य रमादेवीनं च मनोदयनं सूर्यरावनं सह कुटुम्बानां कौण्डिन्यगोत्रस्य श्रीहरिहर भास्कर पल्लवशर्मानन्दस्य मीनाक्षीदेवीनन्दस्य तेजस्विनं सह कुटुम्बानां टङ्गुटोलगोत्रस्य सन्तोषरेड्डनन्दस्य उषश्रीनन्दस्य अंजनेरेड्डं रजतरेड्डं सह कुटुम्बानां कौण्डिन्यगोत्रस्य वासन्तगौडनन्दस्य साईज्योतिनन्दस्य दीपांशगौडनन्दस्य नक्षत्रं सावित्रिनं सह कुटुम्बानां मुलुपालगोत्रस्य वीरप्रवीणरेड्डनन्दस्य चैतन्यानन्दस्य आरुष्टनन्दस्य निर्वाणनन्दस्य सह कुटुम्बानां शिवगोत्रस्य सेन्थिलकुमारं चल्लानं सूर्यकुमारं कार्तिकेयनं सहकुटुम्बानां नागेन्द्रं आश्वेत्रस्य रञ्जितकुमारं च मनीजनं च रेणुकानं च दीपनं च तरुणस्य गौतमकुमारं सह कुटुम्बानां गौतमशिवगोत्रस्य मणिकुमारं सौजन्यनं च वेङ्कटनागरतेजं सह कुटुम्बचौर्यकुलगोत्रस्य राजेन्द्रनन्दस्य श्रेयकानन्दस्य शिवरामकृष्णप्रसादनन्दस्य बालाजीप्रसादं कलावचनं सह कुटुम्बानां कलावचनं सह कुटुम्बानां धनञ्जयगोत्रस्य वीरवेङ्कटसत्यनारायणवर्मनन्दस्य सृजनवर्मानन्दस्य लक्ष्मीश्रुतिनमयानं ऋषीनं सह कुटुम्बानां वसिष्ठगोत्रस्य वेङ्कटसौनशिल्पनदियमर्चनं सह कुटुम्बानां श्रीवत्सलगोत्रस्य जगन्मोहनरावनन्दस्य भावनं साईमानसनं भारतनं सह कुटुम्बानां वसिष्ठगोत्रस्य वेङ्कटशोभनशिल्पनदियमर्चनं सह कुटुम्बानां श्रीवत्सलगोत्रस्य जगन्मोहनरावनन्दस्य भावनं साईमानसनं भारतनं सह कुटुम्बानां राजनगोत्रस्य श्रीकल्याणनन्दस्य सुधारणिनन्दस्य श्रीवैष्णविनं सह कुटुम्बानां वेणुनगोत्रस्य अश्विनगणनन्दस्य पावनं च भीमरेड्डं सह कुटुम्बानां वेदरगोत्रस्य राकेशनं सह कुटुम्बानां कोणालगोत्रस्य दुर्गाप्रसाद सुब्रक्ष विश्ववेङ्कटसहितमानं जान्हवी गौरीप्रियानं सह कुटुम्बधवनगोत्रस्य अग्निमैत्राणां श्रुतीनाम् आरुष्टं ज्ञानेश्वरं रत्नमानं सह कुटुम्बानां परिगोत्रस्य अरुणकुमारं बबितनं गुणाध्ययनं गुणवर्धनं सह कुटुम्बानां परिगोत्रस्य अनिलकुमारं सत्यशतं सुदीक्षणं समञ्चकरं चन्द्रकरानं सह कुटुम्बं चरिकुलगोत्रस्य मोहनरेड्डं सुचितं श्रीराजं श्रीलक्ष्मण राजारेड्डं सह कुटुम्बानां गमनगोत्रस्य रङ्गेगौडनन्दस्य मंगमानं सायरङ्गुणं तुलसीनं सह कुटुम्बानां श्रीशट्लगोत्रस्य वेङ्कटगुरुचरणं कार्तिकनन्दस्य मधुरमानं साईलक्ष्मी महालक्ष्मीस्य श्रीनिवाससत्यवतीनं सह कुटुम्बानां काप्रवेणुगोत्रस्य राजयानन्दस्य अञ्जम्मानन्दस्य कृष्णानन्दस्य गङ्गामणिनन्दस्य श्रीकान्तनन्दस्य मुरळीनन्दस्य ज्योत्सानं सह कुटुम्बानां पचिकामगोत्रस्य राधाकृष्णनन्दस्य ममतानन्दस्य दीपकनन्दस्य वैशालीनन्दस्य वेङ्कटरावनन्दस्य लीलानन्दस्य सह कुटुम्बानां पशुपलेडिगोत्रस्य श्रीकान्तनन्दस्य मोदनं श्रीयानन्दस्य मुकुन्दनं अनुराधानं सह कुटुम्बानां कौण्डिन्यगोत्रस्य श्रीनिवासकृष्णकुमारं ऋषिकेशनन्दस्य श्रीलक्ष्मण नवीनं दमिकिनं सह कुटुम्बानां देशलगोत्रस्य चन्द्रशेखरेड्डनन्दस्य माधुरीनन्दस्य साईकृष्णरेड्डं च वज्रम्मनं सह कुटुम्बानां भारतीकलगोत्रस्य पुल्लयनन्दस्य हेमवर्धनं सिद्धार्थ साईचन्द्रनन्दस्य भार्गवीनं चारुहरिं दुरतेजनं सह कुटुम्बानां कौण्डिन्यगोत्रस्य श्रीधरगौडनन्दस्य रजितानन्दस्य हर्षवर्धननन्दस्य परिणयनं सह कुटुम्बानां गिरिशट्लगोत्रस्य प्रभाकररेड्डं
वाणेश्वरीनन्दस्य नाग ईश्वररेड्डं सहकुटुम्बानां कौण्डिन्यमुनिगोत्रस्य नरसिंहानन्दस्य सुमित्रानन्दस्य लक्ष्मीपतिनन्दस्य कीर्तनन्दस्य वेदानन्दस्य आराध्यनं सहकुटुम्बानां पुलिकोन्नगोत्रस्य दोड्ल वेङ्कटेश्वरनन्दस्य वेङ्कटरत्ननन्दस्य रमेशनन्दस्य सहकुटुम्बजनार्दनगोत्रस्य श्रीनिवासनन्दस्य पूर्णिमानन्दस्य राहुलनन्दस्य रम्यश्रीनन्दस्य सहकुटुम्बानां बलिचक्रगोत्रस्य वेङ्कटेश्वरनन्दस्य लक्ष्मीनन्दस्य वेङ्कटसाई चैतन्यानन्दस्य सहकुटुम्बानां मराकुलगोत्रस्य विजयकुमारनन्दस्य नागलक्ष्मीनन्दस्य संतोषकुमारनन्दस्य अनूषानन्दस्य सान्वीनन्दस्य श्रेयानन्दस्य साईकिरणनन्दस्य राजेश्वरनन्दस्य सहकुटुम्बानां गुण्डकुलगोत्रस्य नागराजनन्दस्य कृष्णवेणनन्दस्य विनीतानन्दस्य अक्षितानन्दस्य भ्रमराम्बानन्दस्य सहकुटुम्बानां गिरिराजलगोत्रस्य श्रीनिवासरामनन्दस्य धनलक्ष्मीनन्दस्य आदित्यानन्दस्य पार्वशरदनन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य सुनीलनन्दस्य श्रीकरानन्दस्य धीरजनन्दस्य सञ्जनानन्दस्य सहकुटुम्बानां प्रकृतगोत्रस्य विजयगोपालनन्दस्य लक्ष्मीकुमारनन्दस्य शरच्चन्द्रानन्दस्य लास्यानन्दस्य सिद्धान्तजितेन्द्रानन्दस्य सहकुटुम्बानां कृष्णसूर्यगोत्रस्य नागभूषणललितानन्दस्य वीरेन्द्रनन्दस्य सुमनश्रीनन्दस्य आश्रितनन्दस्य अनीशनन्दस्य आद्यानन्दस्य यानन्दस्य सहकुटुम्बानां देवगोत्रस्य कुमारबाबुनन्दस्य प्रशान्तिनन्दस्य यजुर्वेदकुमारनन्दस्य वेङ्कटरमणनन्दस्य आनन्दम्मनं सहकुटुम्बं सङ्गमगोत्रस्य सुधोदण्डनन्दस्य पद्मावतीनन्दस्य हरिप्रसादनन्दस्य मधुरानन्दस्य मकरानन्दस्य चन्द्रप्रकाशनं ज्योतिर्लिङ्गं देवशानं सहकुटुम्बानां बैडिपालगोत्रस्य अमरेन्द्ररेड्डनन्दस्य लिङ्गारेड्डनन्दस्य वसुमतीनन्दस्य विजयभास्करं हरिप्रियं धन्वीरेड्डं मन्वीरेड्डं सहकुटुम्बं निसर्गगोत्रस्य ग्रहकुमारनन्दस्य माधवेन चिन्मयातं लिङ्गं सुभद्रणं सहकुटुम्बानां वाग्दालगोत्रस्य लिंगम नन्दस्य लावण्यनन्दस्य अंजनानन्दस्य मणिहासन सहकुटुम्बं चण्डीश्वरगोत्रस्य विवेकानन्दनन्दस्य लीलावतीनन्दस्य विक्रान्तनन्दस्य भद्रेण मनस्विन मर्षिनं सहकुटुम्बानां वेणुगोत्रस्य माधवीनं सहकुटुम्बानां तरायगोत्रस्य शेखरं धननिधनं दीक्षणं सहकुटुम्बं कपिलमार्गोत्रस्य राजेश्वरनन्दस्य पुष्पानन्द अभिषेकश्रुतिप्रियानन्द सहकुटुम्बानां मात्रेयगोत्रस्य वेङ्कटगोपाल कृष्णमूर्ति सत्यनारायणसुन्दरनन्दस्य वेङ्कटसूरश्रीराम सुब्बानन्द लीलाहरिप्रियानन्द सहकुटुम्बानां मार्कण्डेयगोत्रस्य श्रीनिवासनन्दस्य मालतिन लक्ष्मीकान्तः नृत्यकरणं सहकुटुम्बानां असमनेलगोत्रस्य साईनाथनन्दस्य माधवीनन्द सहकुटुम्बधनानन्दगोत्रस्य धर्मेन्द्रनन्दस्य शोभानन्दस्य हर्षद्रन् राधिकानन्द सहकुटुम्बानां वैडिपालगोत्रस्य परसाईकृष्णनन्दस्य वेङ्कटरमणनन्दस्य दुर्गालक्ष्मीनन्दस्य मणिकण्ठनन्दस्य नागलक्ष्मणं सहकुटुम्बानां भार्गवश्रोत्रस्य विजयकृष्णं ललितानन्द सहकुटुम्बानां गणपतिगोत्रस्य पट्टाभि रामारामनन्दस्य बालसरस्वतीनन्दस्य रविकुमारनन्दस्य तरुणनन्दस्य वन्दनानन्दस्य सहकुटुम्बानां कासपतिगोत्रस्य पट्टाभि रामारामनन्दस्य बालसरस्वतीनन्दस्य रविकुमारनन्दस्य लक्ष्मीनन्दस्य आदित्यरामनन्दस्य सहकुटुम्बानां जयचण्डगोत्रस्य रसयनन्दस्य ललितानन्दस्य वरुणकुमारनन्दस्य तरुणनन्दस्य मन्दनानन्दस्य सहकुटुम्बानां लक्ष्मीन्द्रगोत्रस्य सुब्रह्मण्यनन्दस्य पल्लवीनन्दस्य अव्यश्रीनन्दस्य साईचरणनन्दस्य सहकुटुम्बानां विनाकुलगोत्रस्य श्रीनिवासनन्दस्य दिव्यानन्दस्य वरन्तीनन्दस्य सहकुटुम्बानां चण्डीश्वरगोत्रस्य अशोकनन्दस्य प्रेमलतानन्दस्य राहुलनन्दस्य राकेशं सहकुटुम्बानां चण्डीश्वरगोत्रस्य अशोकनन्दस्य प्रेमलतानन्दस्य राहुल राकेशं श्यामलं निर्मलकुमारनन्दस्य दिवाकरं दलितनं सहकुटुम्बानां परमेश्वरगोत्रस्य रमेशकुमारनन्दस्य सुभानन्दं कार्तिकनन्दस्य सहकुटुम्बानां तम्मेदलगोत्रस्य कृष्णानन्दस्य निर्मलानन्दस्य शिवानन्दं सहकुटुम्बानां मातृगोत्रस्य आदित्यनन्दस्य निहारिकानन्दं सहकुटुम्बानां चेगोलगोत्रस्य श्रीधररेड्डनन्दस्य प्रसन्नलक्ष्मीनन्दस्य संतोषरेड्डनन्दस्य जयश्रेड्डं सहकुटुम्बं चौडलगोत्रस्य महेन्द्रयादवनन्दस्य कुमारानन्दस्य स्नेहानन्दस्य साईशरणनन्दस्य मनोजनन्दस्य मल्लिकार्जुननन्दस्य पद्मानन्दं सहकुटुम्बानां कौशिकगोत्रस्य अरोकुमारनन्दस्य संगीतकुमारीनन्दस्य हिमानन्दं रियांशनं सहकुटुम्बं श्रीवत्सगोत्रस्य सूर्यकुमारं उषानं महाजनं सन्दीपनं सहकुटुम्बं धनाधरगोत्रस्य बालयनन्दस्य जनाबाबुनन्दस्य आनन्दनन्दस्य सौजन्यनन्दस्य तनुश्रीलक्ष्मणनन्दस्य नवमिका श्रीलक्ष्मणं सहकुटुम्बं वेदलसगोत्रस्य रामकृष्णं सीतालक्ष्मणं श्रीलक्ष्मणं अन्नपूर्णं सहकुटुम्बानां आर्यकुमारगोत्रस्य वेङ्कटस्वामिनन्दस्य पद्मावतीनन्दस्य नित्यश्रीनन्दस्य आदित्यनन्दस्य अंजमानन्दस्य वेङ्कप्पनं सहकुटुम्बानां अनन्तरशिवगोत्रस्य
आन्ध्रगोत्रस्य रतन्नन्दस्य राजेश्वरणं सहकुटुम्बानां मक्षिन्द्रगोत्रस्य नरसिंहगौडनन्दस्य अक्षन्द्रगोत्रस्य नरसिंहगौडनन्दस्य स्वप्नानन्दस्य लक्ष्मीकान्तनन्दस्य हेमन्तनन्दस्य लक्ष्मीनन्दस्य साई शारदानां सहकुटुम्बानां सनातनगोत्रस्य सनातनगोत्रस्य बालैनन् वेङ्कटेश्वरगोत्रस्य वेङ्कटरेड्डनन्दस्य श्रीदेवीनन्दस्य नवैतनं सहकुटुम्बानां श्रीशैल्यगोत्रस्य राघवेश्वररावनन्दस्य रमादेवीनन्दस्य रविकृष्णनन्दस्य दयादेवीनन्दस्य धन्वीनागसायीश्वरनन्द सहकुटुम्बमुनिचक्रगोत्रस्य रुमिणिचक्रगोत्रस्य वेणुमाधवनन्दस्य मोहिनीचन्द्रनन्दस्य नित्यसहस्रनं जैत्रसहस्रनं सहकुटुम्बानां अनन्तरगोत्रस्य श्रीनिवासनन्दस्य मञ्जुलानन्दस्य साईकृष्णं दक्षिणानन्द सहकुटुम्बानां कसप्रगोत्रस्य निखिलनन्दस्य अनौशानन्द सहकुटुम्बानां पालकोटगोत्रस्य महेन्द्ररेड्डनन्दस्य गीतानन्दस्य ऋषिकरेड्डं सहकुटुम्बं चण्डोत्सगोत्रस्य रविनन्दस्य राधिकानन्दस्य अविनाशनन्दस्य वीरस्वामिनन्दस्य लक्ष्मणं सहकुटुम्बं शिवगोत्रस्य शङ्करनन्दस्य शैलजानन्दस्य ओङ्कारनन्दस्य शिवानन्द सहकुटुम्बं पुण्करगोत्रस्य वेङ्कटनारायणनन्दस्य ऋषावित्रनन्दस्य इतरश्रीनिवासनन्दस्य मोहनं सहकुटुम्बं बैडिपालगोत्रस्य कोटवीरवेङ्कटसत्यनारायणनन्दस्य श्रीलक्ष्मीनन्दस्य साई दुर्गाप्रसादनन्दस्य वेङ्कटतेजनन्दस्य सहकुटुम्बं नागेश्वरगोत्रस्य श्रीनिवासन स्वाधीनं विशिकामशिकानं सहकुटुम्बानां अत्यग्रमणस्वरस्य पाणप्रकाशानन्दस्य नागरेगानन्दस्य योगाश्वरनन्दस्य पाण्डुनन्दस्य भाग्यमानं सहकुटुम्बं नक्षत्रगोत्रस्य भिक्षवरदत्तमणि श्यामकुमारनं साईकुमारनं स्वातीनं सहकुटुम्बानां नक्षत्रगोत्रस्य गार्गीगोत्रस्य श्रीनिवासानन्दस्य वसन्तानन्दस्य निहितानन्दस्य नितिनशयनं सहकुटुम्बानां गणापरगोत्रस्य साईरुनन्दस्य लक्ष्मीनन्दस्य हेमन्तप्रसादनन्दस्य नन्दिनीनन्दस्य अच्युतगोत्रस्य गणेशनन्दस्य चन्द्रकलानन्दस्य विनयकुमारनन्दस्य स्नेहितानन्दस्य लिङ्गमनन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य कारिजातनन्दस्य वेङ्कटेशनन्दस्य मन्दिरानन्दस्य लक्ष्मीप्रसन्ननन्दस्य सहकुटुम्बानां गणापरगोत्रस्य साईरुनन्दस्य लक्ष्मीनन्दस्य हेमन्तप्रसादनन्दस्य नन्दिनीनन्दस्य साईकीर्तनं सङ्गीतनं सहकुटुम्बानां पशुपुरगोत्रस्य स्वप्नानन्दस्य नागचन्दनानन्दस्य नितिनं सहकुटुम्बानां कौण्डिन्यगोत्रस्य वेङ्कटकृष्णफलेन्द्रनन्दस्य अञ्जनी विजयकुसुमकुमारनन्दस्य विष्णुतेजकार्तिकनन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य प्रदीपनन्दस्य पद्मावतनन्दस्य वासन्तनन्दस्य बालमहेशं सहकुटुम्बं श्री भगवता अग्नेय भगवद्गीतार्थं प्रार्थयन्ते देवी पशुदेवता पूजासेवं ध्यानं महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीमातं ध्यायामि ध्यानरूपेण आवाहयामि सिंहासनार्थं नक्षत्रान् समर्पयामि पादयोः पाद्यं हस्तयोः अर्घ्यं मुखे आचमनं समर्पयामि शुद्धोदकस्नानं पश्चात् यज्ञोपवीतार्थम् अलङ्करणार्थं पुष्पं समर्पयामि श्रीमात्रे नमः नानाविध परिमलपत्रपुष्पपूजां करिष्ये ओं जातवेदसे सनवामसोमवराति यतो निदहाति वेदः सानाः परुषदति दुर्गा निविश्वानावे वसन्तं दरिताद्यज्ञे तामग्निवर्णान्तपदान्तेन वैरोचनीं कर्मफलेषु दुष्टाः दुर्गां देवीं कुन्दरणमहं प्रपद्ये सतरसितरस्य नमः अग्ने स्तम्भारयाणव्य अस्मान् स्वस्तिवृत दुर्गान् विश्वाः ओष्ठरुद्रीपफलान उर्वे भवातोकायदन यायदयोः विश्वानिनो दुर्गः जातवेदस्यन्नुन्न आवादरिताति परिषि अग्ने त्रिवन्मनसा गुणानोऽस्माकं गोत्रविदातनो नः तदनादितकुंसः मानमुग्रमध्यगं मुमेव परमास्वस्तात् सानास्परुजति दुर्गारविस्वाक्षामद्देव अतिदुरिताद्यज्ञे प्रश्नोशिकान्येभ्यो त्वरेदनाश्च होता नव्यश्चतत्सि सञ्जा आग्ने सर्वं विप्रिय स्वास्मभ्यञ्चोपगमाय दश्वा गोभिर्दुष्ट मय्योदशत्यन्तवेन्द्र विष्णोरसञ्चरे मनागस्य पृष्ठमहिनन्मदानो वैष्णवेयं लोक हमादिन्दाङ्गाध्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ॐ शान्तिः धीमाय नमः नानाविधपरिमलपत्रपुष्पपूजां समर्पयामि धूपम् साक्षात् देवन्दस्य नैवेद्यम् ओं भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यं दर्पेण परिचिन्त्यामि अमृतमस्तमृता वस्त्रणमसि बोधस्करमरणं
ज्ञानायस्व मध्यमध्ये मस्तप्रकर्माणे ज्ञानायस्व पानस्व ज्ञानायस्व मध्यमध्ये मने मस्तप्रक्षाल्यामि मस्तप्रक्षाल्यामि शुद्ध आत्मनियन्दवर्तयामि श्रीमात्रे नमः ताम्बूलार्थं नक्षत्रान् समर्पयामि कर्पूरनीराजनम् ओम ओम मंत्रपुष्पं नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुं प्रचोदयात् महालक्ष्मी च विद्महे विष्णुमत्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मा शिवो मे अस्तु सदा शिवं वेदोक्त सुवर्ण दिव्य मंत्रपुष्प प्रदक्षिण नमस्कार साष्टांग नमस्कार अपराध नमस्कार पूजनयोग्य मंत्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरी यत्पूजितं मया देवी परिपूर्णं तस्मै द्यावाहन षोडशोपचार पूजां समर्पयामि।